Hello kids, welcome to Priya Kids Telugu Stories and Songs. अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरल्लाजवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं संभजे। विष्णवे जिष्णवे शङ्खने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजित श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका। राक्षसक्षोभित सीतया शोभितो दण्डकारण्यभू पुण्यता कारणः लक्ष्मणो नान्वितो वानरैः सेवितो अगस्त्य सम्पूजितो राघव पातु माम्। धेनुकारिष्टको रमिष्टकृद्वेषिणो केशिहा कंसहृद्वंशिकावादकः पूतना कोपका सूरजाखेलनो बालगोपालका पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडं बोधवत् त्रोलसद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताम्बृद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः राजमानाननं रत्नमौलिं लसत् कुण्डलं गण्डयो हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पूरुषस्य स्पृहं हृत्ततः सुन्दरं कर्तृविश्वंभर तस्य वस्यो हरिर्जायते सत्वरम्। अच्युतं केशवं
రామనారాయణం కృష్ణదామోదరం వాసుదేవం హరిం శ్రీధరం మాధవం గోపికా వల్లభం జానకీ నాయకం రామచంద్రం భజే इति श्री शङ्कराचार्य विरचितमच्युताष्टकं सम्पूर्णम् अच्युताष्टकम् థ్యాంక్స్ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని అప్డేట్స్ కోసం బెల్ ఐకాన్ ట్యాప్ చేయండి. ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్. బై బై. హ్యావ్ ఏ గుడ్ డే.